नमो नमः। अद्य वयं प्रौढमनोरमायाः उपदेशपदार्थविषये चर्चयामः। मान्याः, अत्र उपदेशपदार्थः कुत्र आगच्छति इति जिज्ञासायां तत् सूत्रम् आगच्छति उपदेशे जनुनासिक इति। तत्र उपदेश इति पदार्थः वर्तते। तस्य पदार्थस्य अनुवृत्तिः हलन्त्यम् इत्यस्मिन् सूत्रेऽपि भवति। अत्र जिज्ञासा जायते, उपदेश पदार्थे कः प्रत्ययः वर्तते, उपदेश पदार्थस्य अर्थः कः वर्तते, उपदेश इति पदे प्रत्ययः कः, तस्य उपदेश पदस्य अर्थश्च कः इति जिज्ञासा जायते। अत्र भट्टोजी दीक्षिताः भिन्नं मतं प्रतिपादयन्ति, अन्ये आचार्याः भिन्नं मतं प्रतिपादयन्ति। भट्टोजी दीक्षितानां मते उपदेश इत्यत्र उपसर्गपूर्वकं दिश धातुः घञ् प्रत्ययः भावे क्रियते। उपसर्गपूर्वकं दिश धातुः अर्थः उच्चारणं वर्तते, ततः घञ् प्रत्ययः भावे क्रियते। भावे इति शास्त्रं वर्तते, तत्शास्त्रं कथयति सिद्धावस्थापन्ने धात्वर्थे वाच्ये धातुः घञ् स्यात्। अतः भावः इत्युक्ते सिद्धावस्थापन्नः अत्र धात्वर्थः वर्तते। अतएव अस्मात् धातुः उपदिश उपसर्गपूर्वकं दिश धातुः घञ् प्रत्ययः भवति। अनेन प्रकारेण उपदेश पदार्थस्य अर्थः भवति आद्योच्चारणम्। यतोहि उच्चारणम् इति दिश धातोः अर्थः उप इति वर्तते, अतएव आद्यत्वं तेन बोध्यते। चेत् उपदेश इत्यस्य पदस्य समुदितार्थः भवति आद्योच्चारणम् इति। आद्यत्वं तत्र उच्चारणे कीदृशं वर्तते तत् जिज्ञासायां वदति। आद्यत्वं च अज्ञात स्वस्वरूप ज्ञापकोच्चारणम् इति। अर्थात् अज्ञात स्वस्वरूप ज्ञापकोच्चारणं यत्र भवेत् तत्र उपदेशः वर्तते इति भट्टोजी दीक्षित मते समायाति। तेन सन इत्यादिषु आद्योच्चारणता वर्तते, अतएव नकारस्य संज्ञा हलन्त्यम् इत्यनेन शास्त्रेण भवति। अन्ये आचार्याः यथा भाष्यकाराः ते उपदिश्यते अनेन इति व्युत्पत्त्या उपसर्गपूर्वकं दिश धातुः घञ् प्रत्ययः कर्णे आचार्येण भगवता भाष्यकारेण संसाध्यते। तथैव वृत्तिकाराः अपि उपदेशने जनुनासिक इति न्यासं कृत्वा तत्र करणार्थे एव उपदेश पदस्य शक्तिम् अङ्गीकुर्वन्ति। अर्थात् उपदिश्यते अनेन उपदेशः। अस्मिन् विषये प्रौढमनोरमायां भट्टोजी दीक्षिताः कथयन्ति, यद्यपि उपदिश्यते अनेन इति करणव्युत्पत्त्या शास्त्रम् उपदेशः इति भाष्यवृत्त्यादिषु व्याख्यातं, तथापि तत् प्रौढिवादमात्रम्। यद्यपि भगवता भाष्यकारेणापि अथ च वृत्तिकारेणापि
उपदिश्यते अनेन इति करण व्युत्पत्त्या केन उपदिश्यते इति जिज्ञासायां शास्त्रम् उपदेशः इति व्याख्यानं कृतं तथापि एतत् भाष्यं यद्वर्तते तत् प्रौढिवादमात्रम् प्रौढ्या बोधयितुं वादः प्रौढिवादः बलात् बोधयितुम् इच्छन्ति यतो हि कारणं किं वर्तते किमर्थं कीदृशम् अत्र बाधकं वर्तते तदा कथयति कर्णे घयः दुर्लभत्वात् कर्णे घयः दुर्लभः वर्तते अत्र कर्णे घयः भवितुं नार्हति दुर्लभः इत्युक्ते दुःखेन लभ्यः वर्तते अर्थात् येन केन प्रकारेण यदि लाभोऽपि स्यात् तो येन केन प्रकारेण लाभः स्यात् चेत् दुर्लभः इति पदेन तस्य व्यवहारः भवति तो अत्र केन एतादृश तत्र उपायेन तत्र दुष्करोपायेन अत्र प्राप्यते घयः तदा कथयति यदि कदाचित् अकर्तरि च कारके संज्ञायाम् इति शास्त्रेण घय प्रत्ययः क्रियते संज्ञायाम् इत्यत्र क्वचित् असंज्ञायामपि इति कृत्वा तथापि ल्युटाबाधात् यदि एतादृशं दुष्करं व्याख्यानं यद्यपि तत्र अकर्तरि च कारके संज्ञायाम् इत्यत्र संज्ञायामेव भवति क्वचित् असंज्ञायाम् इति व्याख्यानं दुष्करं व्याख्यानं यदि संपाद्य अत्र उपदेश उपसर्गपूर्वक दिश धातुः घय प्रत्ययः क्रियते तथापि तन्न कर्तुं शक्यते ल्युटाबाधात् तत्र ल्युट् प्रत्ययः बाधकः वर्तते कथं तदा कथयति अजभ्यां स्त्रीखलनाः स्त्रियाः खलनौ विप्रतिषेधेन अजभ्याम् इत्यत्र पंचमी द्विवचनं वर्तते अत्र ल्यवलोपे कर्मण्यधिकरणे च इत्यनेन शास्त्रेण तत्र पंचमी वर्तते इत्यनेन वार्तिकेन पंचमी वर्तते तत् वार्तिकं कथयति यत्र ल्यप् इत्यस्य लोपः वर्तते ल्यप् नास्ति तस्य ल्यवन्त तस्याः ल्यवन्तक्रियायाः यत् कर्म वर्तते अधिकरणं वर्तते तत्र पंचमी भवति तस्य उदाहरणं भवति श्वशुरात् जिह्रेति तत्र श्वशुरं वीक्ष्य जिह्रेति इत्यर्थः अर्थात् वीक्ष्य या क्रिया वर्तते ल्यवन्तक्रिया वर्तते तस्य कर्म वर्तते श्वशुरं तत्र पंचमी भवति श्वशुरात् इति भवति तथैव अत्रापि अजभ्याम् इत्यत्र क्रिया तत्र अजभ्यां प्रबाध्य तत्र अजपौ प्रबाध्य तो प्रबाध्य इति ल्यवन्तक् क्रियाम् आदाय तस्य कर्म वर्तते अजपौ अजपौ अच्च अप्च इति अजपौ अर्थात अजपौ प्रबाध्य अच प्रत्ययं प्रबाध्य अप प्रत्ययं च प्रबाध्य किं भवति स्त्री खलनाः स्त्रियः अर्थात स्त्री लिंगकाः प्रत्ययाः स्त्री प्रत्ययाः भवन्ति अथ च खलर्थ प्रत्ययाः भवन्ति ल्युट् प्रत्ययश्च भवति परन्तु अग्रे यदि एतेषाम् अर्थात स्त्री प्रत्ययः अपि प्राप्तः वर्तते ल्युट् प्रत्ययोपि प्राप्तः वर्तते अथ च खलर्थ प्रत्ययोपि प्राप्तः वर्तते चेत् किं भवति तो स्त्रियाः खलनौ विप्रतिषेधेन तत्र स्त्रियाः खलनौ इत्यत्र स्त्रियाः इत्यत्रापि पंचमी वर्तते अर्थात प्रबाध्य
स्त्रीं प्रबाध्य स्त्री प्रत्ययं प्रबाध्य खलनौ खलर्थ प्रत्ययाः भवन्ति लुट् प्रत्ययश्च भवति। अतएव सर्वाधिक बलीयान् प्रत्ययः तत्र लुट् प्रत्ययः वर्तते। अतएव लुट् प्रत्ययः एव भवति, अन्ये प्रत्ययाः तत्र न भवन्ति। अतएव ल्युटाबाधात् कथयति ल्युटाबाधात्। अग्रे अस्य उपदेश पदार्थस्य अन्येन केनचिद् उपायेन तत्र सिद्धि स्यात् एतदर्थं पुनः पूर्वपक्षिणा प्रयासः क्रियते। अग्रे पूर्वपक्षी कथयति अस्तु यदि अकर्तरि च कारके संज्ञायाम् इत्यनेन शास्त्रेण न भवितुमर्हति अत्र घञ् प्रत्ययः, तथापि पुंसि संज्ञायां घः प्रायेण इत्यनेन शास्त्रेण स्यात्। तत्र पुंसि संज्ञायां घः प्रायेण, तो प्रायेण इत्यस्य संबंधः तत्र संज्ञायाम् इत्यनेन सह भविष्यति, संज्ञया सह भविष्यति, संज्ञायाम् इत्यत्र भविष्यति। तदा संज्ञायां प्रायेण घः भवति पुंस्त्वविशिष्टे, क्वचित् असंज्ञायामपि भवति इति कृत्वा प्रथमदृष्ट्या अत्र पुंसि संज्ञायां घः प्रायेण इत्यनेन भवेत्। तदा कथयति असंज्ञात्वात्, अत्र संज्ञा नास्ति, उपदेशः कस्यचित् वस्तुनः संज्ञा नास्ति, अतएव असंज्ञात्वात् अत्र पुंसि संज्ञायां घः प्रायेण इत्यनेन घः प्रत्ययो न भविष्यति। पुनः कथयति प्रायिकत्वं तत्र वर्तते, प्रायिकत्वं संज्ञायाम् इत्यत्र संबध्यते चेत् भविष्यति। तदा कथयति यदि प्रायिकत्वम् इत्यस्य संज्ञायाम् इति सम्बन्धः क्रियते चेत् तन्न कर्तुं शक्यते। यतो हि भगवता भाष्यकारेण उक्तं यत् न हि उपाधेः उपाधिर्भवति, तो उपाधेः उपाधिः न भवति। यत्र एकं विशेष्य पदं वर्तते अन्यानि विशेषणानि पदानि वर्तन्ते, तत्र विशेष्य पदे एव समेषां विशेषण पदानाम् अन्वयो भवति, सम्बन्धः भवति। परस्परः तत्र परस्परम् अन्वयः न भवति। अतएव घः इत्यत्रैव संज्ञायां प्रायेण इत्यस्य सम्बन्धः भविष्यति। तत्र प्रायेण इत्यस्य सम्बन्धः घः इत्यत्र भविष्यति, न तु संज्ञायाम् इत्यत्र। अतः तत्र एतादृशं व्याख्यानं न कर्तुं शक्यते। तो प्रायेण संज्ञायाम् इति व्याख्यानस्य क्लिष्टत्वात्। अग्रे क्लेशः कः वर्तते, तो न हि उपाधेः उपाधिः भवति इति भाष्यकृतावहेलनाच्च। भाष्यकारेण उक्तम् उपाधेः उपाधिः न भवति, अत्र भाष्यकारस्य अवहेलना भविष्यति। भाष्य तात्पर्यं विरुद्धं भविष्यति। अतएव भाष्य तात्पर्यं विरुद्धं न भवेत्। एतदर्थं तत्र प्रायेण इत्यस्य सम्बन्धः संज्ञायां न स्यात्, अपितु घः इत्यत्रैव स्यात्। अतः तन्न कर्तुं शक्यते, अर्थात् प्रायेण इत्यस्य संज्ञायाम् इत्यत्र सम्बन्धः न कर्तुं शक्यते। अग्रे कथयति तदा अतएव घापवादो हलश्च इति घञ् अपि इह न। अतएव अर्थात अत्र करणे घञ् प्रत्ययः भवितुं नार्हति। करणार्थे उपदिश्यते अनेन इत्यस्मिन् अर्थे इति विग्रहे घञ् प्रत्ययः करणे भवितुं नार्हति इति स्वीकारादेव अतएव इत्यस्य करणे घञ् प्रत्ययः भवितुं नार्हति इति स्वीकारादेव घ इत्यस्य अपवादः यः घञ् प्रत्ययः वर्तते हलश्च इत्यनेन शास्त्रेण तदपि न भविष्यति। किमर्थं? यतो हि अयं नियमः कश्चन वर्तते उत्सर्गापवादयोः समान विषयकत्वम्।
येन न प्राप्ते यो विधि आरभ्यते स तस्यापवादः। अतः यत्र विषयता अपवादस्य भवति तत्रैव यत्र विषयता उत्सर्गस्य भवति, उत्सर्गशास्त्रस्य यत्र विषयता भवति तत्रैव अपवादस्यापि विषयता भवति। अतः यथा पुंसि संज्ञायां घ प्रायेण इति शास्त्रं यथा तत्र किं भावे यथा भावे तत्र करणे एतत् भवति, भावे भवितुं नार्हति, तथैव अत्र पुंसि तथैव अत्र एतत् शास्त्रं यद्वर्तते हलश्च इत्यपि शास्त्रं करणे भवितुं तत्र भावे भवितुं नार्हति। यथा करणे पुंसि संज्ञायां घ भवति तथैव एतदपि शास्त्रम् अर्थात् हलश्च इत्यपि शास्त्रं तत्र करणे एव भविष्यति, भावे भवितुं नार्हति। अतएव उपदेशपदस्य सिद्धिः भवितुं नार्हति, यतो हि तत्र यदि भावे घञ् प्रत्ययः क्रियते चेत् लुट् बाधकः भविष्यति। यदि करणे घञ् प्रत्ययः क्रियते चेत् लुट् बाधकः भविष्यति। अतएव उपदेशपदस्य सिद्ध्यर्थं भावे एव घञ् प्रत्ययः अङ्गीकर्तव्यः। करणे कथमपि घञ् प्रत्ययः भवितुं नार्हति, लुट् इति बाधकः वर्तते। तत्र कारणं वार्तिकं वर्तते। पुनः अग्रे एकः प्रयासः पूर्वपक्षिणा विहितः कृतः। कथयति कृत्य लुटो बहुलम् इति शास्त्रं वर्तते। अतएव बाहुल्कात् अत्र घञ् प्रत्ययः करणे भविष्यति उपदेश पदार्थे। उपदेश इति पदे घञ् प्रत्ययः बाहुल्कात् करणे भविष्यति इति। तदा कथयति बाहुल्कं तु अगतिक गतिः भवति। अगतिकानां गतिः अगतिक गतिः। अत्र गतिः वर्तते। का गतिः? कथयति अत्र गतिः वर्तते यत् घञ् प्रत्ययः भावे स्यात्। अतः भावे घञ् प्रत्ययः स्यात् इति गतिः वर्तते। अतएव अगतिकत्वं नास्ति। अगतिकत्वात् तत्र अनेन शास्त्रेण अर्थात् कृत्य लुटो बहुलम् इत्यनेन शास्त्रेण करणे घञ् प्रत्ययः न भविष्यति। तदेव कथयति बाहुल्कं तु अगतिक गतिः। अतएव एतत् अगतिक गतिः वर्तते यत्र भाव प्रत्ययं सम्पाद्य रूपाणां सिद्धिः भवितुम् अर्हति, तत्र अनेन कृत्य लुटो बहुलम् इत्यनेन शास्त्रेण घञ् प्रत्ययः घञ् प्रत्ययः करणे न क्रियते इत्यत्र प्रमाणं वर्तते प्रक्रियन्ते याभिः। अत्रापि प्रक्रियन्ते याभिः इति यत् केनापि तत्र आचार्येण प्रक्रियन्ते याभिः इति प्रक्रिया एतादृशं रूपं संसाधनम् अर्थात् करणव्युत्पत्त्यारूप संसाधनं कृतं, तत् रूप संसाधनमपि तत्र समीचीनतां न भजते। यतो हि अत्रापि तत्र करणे लुट् प्रत्ययः बाधको भविष्यति। अतएव घञ् अत्रापि न भवितुमर्हति। अतएव अर्थात् घञ् प्रत्ययः तत्र करणे न भवितुमर्हति इति अंगीकारादेव प्रक्रिया इत्यस्यापि सिद्धिः अर्थात् प्रोपसर्गपूर्वक क्रिय धातोः घञ् प्रत्ययः अत्रापि करणे भवितुं नार्हति, भावे एव भविष्यति। तो भावे एव भविष्यति चेत् प्रकरणं प्रक्रिया इत्यनेन प्रकारेण तत्र विग्रहः कर्तव्यो भविष्यति। तदा प्रक्रिया शब्दस्य निष्पत्तिः भविष्यति। तदेव कथयति अतएव प्रक्रियन्ते याभिः इति करणव्युत्पत्तिः अपि परास्ता। ये खलु आचार्याः करणव्युत्पत्तिः क्रियते प्रक्रियन्ते याभिः इत्यत्र प्रक्रियन्ते याभिः प्रक्रिया इत्यत्र ते परास्ताः। यतो हि अत्र करणप्रत्ययः
भवितुम नार्हति, अत्र करणार्थे घञ् प्रत्ययः भवितुम नार्हति, अत्र तु भावे एव घञ् प्रत्ययः भविष्यति यथा उपदेश पदार्थे। अतएव प्रकरणं प्रक्रिया इत्येव उचितम्। अस्तु, अग्रे पुनः चर्चयामः। नमो नमः।